बालवाणी भुवनायाः उपवनम्। एषा बालिका बालिकायाः नाम भुवना। एतद् गृहम् एतद् भुवनायाः गृहं। गृहं परितः उपवनम् अस्ति। उपवने वृक्षाः लताः सस्यानि च सन्ति। वृक्षेषु लतासु च पर्णानि पुष्पाणि फलानि च सन्ति। पुष्पाणां वर्णाः विविधाः। पुष्पाणां गन्धाः विविधाः सुगन्धाः च। एषः भ्रमरः। यत्र यत्र पुष्पाणि सन्ति तत्र तत्र भ्रमराः आनन्देन भ्रमन्ति। एतत् पर्णं। पर्णस्य वर्णः हरितः। गृहस्य समीपे पारिजातवृक्षः अस्ति। पारिजातपुष्पाणि प्रातः विकसन्ति। प्रातः एव एतानि पुष्पाणि वृक्षात् पतन्ति। वृक्षस्य अधः भूमिः पारिजातमयी अस्ति। जपापुष्पाणि अत्र तत्र सन्ति। 10 रक्तवर्णजपापुष्पाणि, 7 श्वेतजपापुष्पाणि, 3 पीतजपापुष्पाणि च सन्ति। भुवना पठन उत्पीठिकायाम् इष्टवर्णपुष्पं स्थापयति। एतत् तडागम्। तडागे कमलानि सन्ति। एतस्य कमलस्य वर्णः ताम्रः। तस्य कमलस्य वर्णः श्वेतः। दाडिमवर्णकमलानि तत्र सन्ति। अनुवर्तिष्यते।